अग्रदस्ते कमिष्यामि मन्नन्दीकुशकण्टकान् इति सीतापि युत्तिम् एष पर्णमामि तां सरद सदम् अम्ब पादुके श्यां मणिमण्डपिकासु रङ्गवतुः ददधीनानि कदा कदा निवश्यन् ददनीनपरिग्रमो मुहुन्तः पादुके दर इवयो इत्थं योत्सिद्धम् अनन्त्यनन्तरभूम्नः रजसा तमसा स दुष्टसत्वे कघनेकसेदसि मामके मुहुन्तः उचितं मृगया विहारम् इच्छन् भवतीमातृतपादुके पदाद्यां शमया जगदाम् अभित्रयाणाम् अवने देवी पतावने तवयैव समचिदाना अभिगन्धा भवति स्वयं मुहुन्तः सरसा भवदीं तथाधिगच्छे विद्रुतकोप्यपदस्पृचा भवत्या उभयो मधुवेदिपादरक्षे तदनीनां गदिम् आमनन्ति सन्दः सपृशदशिरसा पतेन स त्वां कदिम् उत्थिच्य मुकुन्दपातिहे द्वयो अवरोहदि पश्चिमपदां स्वात् अधिरोहन्यनगद्वेदपूर्वेष पदि चैत्रयात्रां विबुधान्धुरवपुराध्वतीतः नियतिं मणिपादुके भवत्या रमते बद्मनि रङ्गसार्भौमः निजसं हननपृसलास्यं सरदि त्वाम् अधिरुक्य रङ्गनादः पदरक्षिणे भावनन्ममास्तां प्रसिहास्वादम् अधः परं त विद्मः पदयो रयनोपरस्य पुंसः तदनुगृहाज्ञविहारभतदेर्वा शिरसो मणिपादुहे सुदीनां मनसो वा मम भूषणं तं येगा गा कृपया मधुबैरिपादरक्षे कठिने सेदसि मामके विहतं मगुडेषु देवोगसां विदत्ते भवति रत्नविसन्तुलेशयोग्यां चरणद्वयमभ्यकस्य सौरे शरदम्बूर्घसाधुरीधुरीणं षडगासुरस्ताडनेऽभिगुप्तं तव शक्त्या किल पादुके ददासि उत्तस्तु सो रङ्गसयस्य शेष आस्थानसुमानममारुरुचो मध्ये निजान्तं मणिपादुहे त्वां लीलापदन्याससखीं प्रपद्ये प्राप्ताधिकारा पतय प्रजानाम् उत्तमसिताम् उत्तमपादुहे उत्तंस त्वाम् रङ्गे सिधुसैरविहारकाले संयोजयन्त्यरिङ्गनसरोजयुग्मे दयानुवात्तामणिपादरक्षे लीलाकदीं रङ्गसशस्य भंसः निचामयन्दो न पुनर्पजन्ते संस्कारकान्तारकदा कदानि विविहान् पूर्वेरुचिरान् विहारान् पदक्रमेण प्रति पद्यमाना प्रभुषि नित्यं मणिपादके त्वं मुरद्भिजो मूत्रिरिव त्रिलोकीं मतेषु मन्येषु महत् स्ववित्तं मुरारे वध्याननाथं किल पादुकेन स्वाभाविकं तस्य यसि प्रभावं कृपाविशेषां समयासमेतां प्रवर्धमानां जगतो विबुध्यै अवैभि नित्यमनुपादिहे त्वाम् आगस्मिहं रङ्गपदे प्रसिद्धिम् उवागदानामुपदावसान्त्यै सुगावगाहां गतिमुत्पहन्तीं पश्यामि सौरे पथवाहिनीं त्वां निम्नेषु लिङ्गेषु च निर्विशेषां सहप्रयादा सततं प्रयाणे प्राप्ताधने सप्सृतपादपीडा अलङ्कनीया सहजैनभुम्ना सा एव सौरेर्मणिपातिहे त्वं पदस्य प्रचारङ्गपदिर्भवद्या विषक्रमे विश्वमिदं क्षणेन ददस्य मेन्ये मणिपादरक्षे तवेव विज्ञातं रुक्तमत्वं सञ्चारयन्ति पदम् अन्नदिष्टः सहायकृत्यं मणिपादरक्षे माधस्तमेका मनुवंशगोप्तुः गोप्तुः गोपायदो गौतमधर्मधारान् तवन्विश्वचरान् असभन्नविष्यन् आरुह्य दाशुम् अवरुह्य सणेन सिद्धान्तभूमिषु पुनर्मणिपादरक्षे विश्रां यदि त्वयि विहारवचेन सौरिः विक्रम्य भूमिम् अखिलां पलिनाप्रतिष्ठां देवे दिवं परिपा माधुकामे आसीदतो दिनकरस्य करोपदाभान् संरक्षितं पदसरोजं वर्यभुस्त्वम् तत्सङ्गमाननचक्रविधि सम्प्रयुक्ता शुद्धिम्बरामधिजगाम शिवदहेतुं रङ्गाधिरजपदरक्षिणी कीतृजि सा गङ्गा बभूव भवति वकथाकथेन वृत्तिं कलां जनयिं भजदा विहारान् कृष्णेन रङ्गरसिकेन कृताचर्याय सञ्चार तव दधा मणिपादरक्षे वृन्दावनं सपदि नन्दनदुल्मासीत् माधस्त्रीमदयचरणप्रमाणे ते विक्रमेश विविदेश सहायभूधे नादस्य साधुपतिरक्षिणकर्मणित्वं दुष्कृतविनाशनदशासु विशङ्गराजः पादामुनिकवचनविक्रमणे भुजानां पञ्चायुधिगरगृहे भजते विकल्पं नित्यं ददैव नियता पदयोर्मुरारे

यावर्तनस्य विवशमादपदप्रचारात् रङ्गेश्वरेण सकलास्य विशेषवाजा लीलोऽसीदेषु तव रत्नशिलाजलेषु मध्ये स्थिदानी कतिचिन्मणिपादरक्षे सभ्यान् विशेषम् अनुत्वम् इति प्रधीमः नित्यं पदामुनिवेशपदं भवद्यां निष्पन्नकल्पमरिमेयपरिच्छदानि शृङ्कारशीतलधराणि भवन्ति काले रङ्गेश्वरस्य ललितानि कदा गतानि भोगच्छनानि कदपि करिकल्पितानि प्रीत्यैव रङ्गनृपति प्रतिपत्यमानः पश्यन्तु नित्यम् इतरेषु परिच्यदेषु प्रत्यासनं भजति काञ्चनपादुके त्वाम् अन्धस्तदीयनयनैः स्वयमुत्तमाङ्गैः आविर्भवशीतिदग्धुवां भुजां भुजैर्वा नश्यन्ते रङ्गरसि विहारकाले वारक्रमेण कृदिनो मणिपादुघे त्वां रङ्गेश्वरे समधिरूढमिगङ्गराजे मादङ्गराजवित्रुदां मणिपादुघे त्वाम् अन्वासदे विस्तृतसारसिद्धादभत्रा सुभसमरलोलहस्तः विष्णोपदं कदिवशाद परित्यजन्तीं लोकेषु नित्यविम विषमेषु समस्प्रचाराम् अन्वेदमर्हति तथाम् अखिलेयः सुरेन्द्रैः गङ्गागदं गरुडध्वजपादुके त्वां विश्रामविष्य तनुजेन्द्रगृहं प्रयादु गुप्तै गवां विहरतो वगदच्चतुद्यं तत्रातु चाणि शरणामनिरङ्गबद्धु तत्सङ्गमेन सुभकानि विसेष्टितानि विभज्यमाननवताललयप्रतिम्ना निर्यन्तरेण निजसञ्चरक्रमेण उन्नासि रङ्गैर्मणिपादुहे त्वं दुःखान् महान् प्रणमदान् दुरितप्रकरोहान् नित्यं न्यये वै जगतो मणिपादरक्षे सत्तास्ति प्रियदनेषु निदानं स्वोभिः स्वतन्त्रसरितस्तदनिवनिवृत्तिः का वा गदा मिदपदेषु निर्विष्टनागशयनेन वरेण पुंसा नस्ते पदे त्वयि पदावनि लोकहोदः स्वं गौगसां ददनुवादनदत्पराणां सत्यपदानि बभदाम् अपदं भवन्ति शरदभगवकाले सद्यजन् योगि निद्रां चरणमुपगदानां त्राणहेदो प्रयास्यन् जलदि दुहितरङ्गान् मन्दम् आदाय देवि त्वयि ददानि स्वयं पदं रङ्गनादः सपृशति पद सरोचं पातुके निर्विघादम् प्रिविसशसि समस्तां देवि सिद्धान्तकक्ष्याम् अपरमभिमुरारे पूर्वमभिरगन्यासु अभिचरणविधीनाम् अग्रिमा शाक्षिणी त्वं विधिभवनम् अनन्ये पादुगे तत्प्रभावा विविधबहुवक्षिदेवे विभ्रम युतकाले अभिलक्षति समनिकेहनि यात्राभिघातं क्लह यदि रसचित्वां षोडशत्रिसहस्रम् నడ తడవిభుయమునాయ చందబుద్ధ ముహుందే ముహురది మహద ముఖ్యత యౌదానా సమయమాసి సంగచక్రాదిసింహాపిసిం పాదుకే పతే అధిగతాఖాన్ మంచువాసాసు సరసిజ నిలయాయ ప్రీదహే సంగహీదం ప్రకటన గుణజాలం పాదుకే రంగబంధో उपनिषदडवीषु क्रीतं तु सदा सनाधं मुनिपरिषदि गीतं गौतमी रक्षणं ते मुङ्घलयन्तो मञ्जुवासा शकुन्तः उषसि निजकुलायादुद्धिदादण्डकेषु स्वयमपि बदरक्षे स्वैरम् आपडयन्ति यमनियमविगतविशुद्धये यन् पश्यन्ति सिद्ध्यै सुरसुलभमात्रं दृश्यते यस्य भूमा सुलभनिखिलभावम् आ

अधिसमुदविवेयं पादुकेदयगिदीनं सुचरितपरिवाहुं सुरभिसेवनीयं परिचरणमुपधाय पादुके पश्यमादः कर्णविलयकेतां कान्तिसिहे विवेकः का। पुरुषमुपनयन्ति पुण्डरीकाक्षमग्रे पुनरुनिवासप्लेशनिवे सदनुम्नः सा मे गुहान् सपदि भवति पादुकेतापसान्त्यै यामो रुडो दिवमिव सुभे सु सेव्यमानो प्रभृमृद्भिः सौदामिन्या सकमलया सस्यजा विद्धिहेदुः काले काले सरदिकरुणा कृष्णमेघः सत्यान् लोगां स्नानदो स्नानदोवारगुणां शङ्खे मदसमधिगुणं सैगतं सज्जया पूर्वं पूर्वं शिरपरिचितं पादिके यत्यजन्त्या निदो नादधितमिदर नियतेन द्वयासौ అగ్రేదేవి తయ సమనసా అగ్రెమంతి వినయగరి వజ్జిదా దా దం తరములి దభవవాదిసే దేవశ్రీమాను జైత్రయాత్రయన పౌరోదన్యా పరిగలయ పౌదుగేసరిష్ణ విద్యా విద్యా విసిగ విసిగ వదనీ రంగబద్ధు वेलादितश्रुतिपरिमळे विक्तिमभेधि विन्यायस्ते विबुधपरिषन्मौले मिथ्यां शत्रुच्चये आसारान् दिवसपरिषदा नित्यम् अभ्यस्तमाना श्रेयो हेतुशिरसि जगदस्तायिनी स्वेनभूम्ना रङ्गाधीशे स्वयमुदीन श्वेतमनन्दमिश्रं गायत्रीवत्रिसदृपदा गण्यजे पादुहेत्वं भवदीम्बरस्य पुरुषस्य रङ्गिणा महिमानमेव मणिपादुमन्महे कदमन्यदा स्वयमिव प्रधिष्ठितः पितिष्ठदि धैपदान् पदं प्रभुः दिधिरष्टमी यदवदार वैभवात् प्रथमादिजगदामजायदः मणिपादुके नमुमनीयवीधिकासु अधिकरक्षोगि धनधान्यक्षुषाम् अभारप्रज्ञादे अचरणचरण्यत्तयससा

यत्र मोदविकल्पना विवृदे सिद्धान्तवारक्रमं सम्भवदपादरक्षे सत्यसुवर्णादिसौरववाक्यगणः यात्रासुरङ्गभतुः प्रथमपरिस्पन्दकारणं भवति इति पादः सहसे सञ्चारवन्ति एकादशी